इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना मणिपुरे निवसन्तः जनाः बालकानां सुरक्षित भविष्यार्थं शान्तिमार्गे चलनाय अभ्यर्थिताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना मिजोरम आइजोल इत्यनयोः बैरबी सैरांग नूतन रेलमार्गं समेत्य 9,000 कोट्यधिकरूप्यात्मिकाः विकास परियोजनाः शुभारम्भिताः। रूसदेशे कामचट्का क्षेत्रे 7.4 तीव्रतायुतः भूकम्पः अनुभूतः। अत्रावधौ सुनामी सञ्चेतनापि प्रसारितास्ति। बैडमिण्टन प्रतिस्पर्धायां सात्विक साईराज रंकीरेड्डी चिराग शेट्टी युगलं विजयेन सह हांगकांग मुक्तस्पर्धायाः निर्णायकद्वन्द्वे प्रविष्टम्। अपि च मुष्टामुष्टि प्रतिस्पर्धायां जैस्मिन लैम्बोरिया नूपुर श्योरणः च ब्रिटेनदेशे विश्व चैम्पियनशिप महिलावर्गस्य निर्णायकद्वन्द्वे प्रविष्टे। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्रिणा नरेन्द्रमोदिना मणिपुरप्रदेशीय युवजनाः अभ्यर्थिताः यत् ते शान्त्या प्रगति कल्याणपथि अग्रे सरेयुः। अद्य श्रीमोदिना मणिपुरे चूडाचान्दपुर जनपदे जनसभा अपि सम्बोधिता। तत्र श्रीमोदिना 30,70,000,000,000 14 विविध विकास परियोजनानाम् आधारशिला अपि स्थापिता। श्रीमोदी मणिपुरे एकदिवसीयायां यात्रायां रतो वर्तते। प्रधानमन्त्रिणा मणिपुरे विकासाय शान्तिः सर्वोपरि वर्तते इत्यपि भणितम्। सर्वैः संघटनैः आग्रहः च कृतः यत् बालकानां सुरक्षित भविष्यार्थं शान्तिपथि चलनस्य महती आवश्यकता वर्तते। मणिपुर की ये धरती आशा और उम्मीद की भूमि है, लेकिन दुर्भाग्य से हिंसा ने इस शानदार इलाके को अपनी चपेट में ले लिया था। मैं सभी संगठनों से अपील करूंगा कि शांति के रास्ते पर आगे बढ़कर अपने सपनों को पूरा करें। एतासु विकास परियोजनासु मणिपुर नगरमार्गाः, सौविध्य परियोजनाः, पञ्चराष्ट्रिय राजमार्ग परियोजनाः, मणिपुर संरचनात्मक विकास परियोजनाः, महिला आवासीय भवनानि, बहवश्च अन्य परियोजनाः समाविष्टाः सन्ति। प्रधानमन्त्रिणा नरेन्द्रमोदिना मिजोरम प्रदेशे आइजोल राजधान्यां वर्चुअल माध्यमेन रेलमार्गं समेत्य 9,000 कोट्यधिक बहवः विकास परियोजनाः शुभारम्भिताः। एताः परियोजनाः विविध क्षेत्रेभ्यः सम्पृक्ताः सन्ति, यथा रेलमार्ग, ऊर्जा, क्रीडा इत्यादयः। श्रीमोदिना 8,000 कोट्यधिकरूप्यात्मिका बैरबी सैरांग नूतन रेलमार्गः उद्घाटितः। एषः मार्गः मिजोरमस्य राजधानीं प्रथमवारं भारतीय रेल नेटवर्क इत्यनेन साकं योजयिष्यति। अवसरेऽस्मिन् प्रधानमन्त्रिणा प्रतिपादितं यत् भारतदेशः विश्वस्य सर्वाधिक द्रुतगामी अर्थव्यवस्था वर्तते। पूर्वोत्तरदेशश्च विकासस्य वाहको विद्यते। तेन एतदपि भणितं यत् प्रशासनम् एक्ट ईस्ट नीतिः पूर्वोत्तर आर्थिकवीथ्याम् एकां प्रमुखभूमिकां निभालयति। Next generation GST reforms have been announced. This means lower taxes on many products, making life easier for families. Before 2014, even daily essential like toothpaste, soap and oil were taxed at 27%. Today, only 5% GST is applicable. During Congress rule, medicines, test kits and insurance policies were heavily taxed. That is why healthcare was expensive and insurance was out of reach for ordinary families. श्रीमोदिना अवसरेऽस्मिन् प्रोक्तं यत् भविष्ये जीएसटी इति परिष्कारः बहूनां पारिवारिकजनानां कृते लाभदायकः भविष्यति। अवसरेऽस्मिन् रेलमन्त्रिणा अश्विनी वैष्णवेन उक्तं यत् बैराबी सैरांग नूतन रेलमार्गः 50 सेतूनां निर्माणं समाह्वानयुतं कार्यम् अवर्तत। Before 2014, the budget for railway for Northeast was only 2,000 crore. Modi ji increased it 5 times to 10,000 crore.
That is the Act East policy of Modi ji. Today, railway projects of 77,000 crore rupees are undergoing construction in the entire Northeast. इतः प्राक् प्रधानमन्त्रिणा मोदिना अद्य नूतन एक्सप्रेस रेलयानानि शुभारम्भितानि। एतेषु सैरांग दिल्ली राजधानी एक्सप्रेस, सैरांग गुवाहाटी एक्सप्रेस, सैरांग कोलकाता एक्सप्रेस समाविष्टाः सन्ति। रूसदेशे कामचट्का क्षेत्रे पूर्वीय तटस्य पार्श्वे अद्य प्रातः भूकम्पः अनुभूतः। रिएक्टर मापिकायां भूकम्पस्य तीव्रता 7.4 मितः आकलितः। भूकम्पानन्तरं कामचट्कायाः क्षेत्रे निवसद्भ्यः जनेभ्यः तत्रत्य स्थानीय अधिकारिभिः सुनामी झञ्झावातस्य सञ्चेतना अपि प्रसारिता। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि समुपलब्धो भविष्यति। भारतेन नेपालदेशे सुशीला कार्की इत्यस्याः नेतृत्वे सुगठितस्य अन्तरिम सर्वकारस्य स्वागतं विहितम्। प्रधानमन्त्रिणा नरेन्द्रमोदिना एकस्मिन् सोशल मीडिया सन्देशे सुशीला कार्की इत्यस्यै अन्तरिम सर्वकारस्य प्रधानमन्त्रित्वेन पदभारग्रहणाय स्वीयाः शुभेच्छाः प्रकटिताः। अत्रान्तरे नेपालस्य राष्ट्रपतिः रामचन्द्र पौडेलः अन्तरिम प्रधानमन्त्रिणः प्रार्थनामङ्गीकृत्य प्रतिनिधिसभाञ्च प्रभज्य अग्रिमवर्षस्य मार्च मासस्य 5 दिनाङ्के नवसंसदीय निर्वाचनानां घोषणाम् अकरोत्। युवा कार्य खेलमन्त्रिणा मनसुखं मंडाविया इत्यनेन भणितं यत् विकसित भारतस्य युवा संवादनेतारः युवा नेतृत्वयुतस्य लोकतन्त्रस्य वास्तविक दृष्टान्ताः विद्यन्ते, ये सर्वविध परिवर्तनं कर्तुं शक्यन्ते। अद्य नवदिल्ल्यां समायोजिते विकसित भारत यंग लीडर्स डायलॉग 26-द्विसहस्रतमवर्षाय च कृते कार्यक्रमे श्री माण्डविया प्रतिपादितं यत् अद्य प्रभृति प्रारब्धा एषा क्विज प्रतियोगिता आगामि मासे 15 दिनाङ्कं यावत् समाप्तिं प्रति यास्यति। तेन प्रोक्तं यत् एषा प्रतियोगिता माय भारत पोर्टल इत्यत्र अपि उपलब्धा वर्तते। केन्द्रीयमन्त्रिणा उक्तं यत् मञ्चमिदं विकसित भारतस्य दृष्टिकोणं प्रपूरयितुं युवजनानां प्रतिभाक्षमतानां च उपयोगार्थं निर्मितः अस्ति। डॉ मंडाविया वर्येण भणितं यत् इदं विकसित भारत यंग लीडर्स संवाद कार्यक्रमस्य द्वितीयं संस्करणं विद्यते। तेन प्रोक्तं यत् संवादः एषः केवलं दिवसात्मकः कार्यक्रमः नैव वर्तते। इदम् आत्मनिर्भर भारतस्य अविराम उपलब्धिः दृष्टिकोणः विद्यते। लोकसभाध्यक्षः ओम बिरला इत्येषः आशां प्रकटितवान् यत् विधानमण्डले तादृशाः मञ्चाः भविष्यन्ति यत्र जनप्रकरणानां सार्थकचर्चाः वादविवादाश्च प्रवर्तिष्यन्ते, सहैव यत्र सामाजिक राष्ट्रहिताय च उपयुक्तनिर्णयाः स्वीकरिष्यन्ते। सः अद्य बेंगलुरू नगरे राष्ट्रमण्डल संसदीय संघस्य 11स्य भारतक्षेत्रसम्मेलनस्य समापनसत्रे एतत् प्रख्यातवान्। असौ प्रोक्तवान् यत् द्विदिवसीये अस्मिन् सम्मेलने उद्देश्य प्राप्तये सहायकप्रक्रियाणां चर्चा समभवत्। श्री बिरला प्रोदीरितवान् यत् विधायकाः उत्तरदायित्वयुताः भवेयुः, सहैव सदने कृतानां व्यावसायिक आदानप्रदानानां निर्णयानां च सूचना जनतावर्गाय अपि प्रापयेयुः। सः सांसदानां राजनीतिकसम्बन्धान् अतिक्रम्य सामाजिकहिताय सक्रियरूपेण भागग्रहणार्थम् आह्वानम् अकरोत्। सः वार्ताहरान् अपि प्रार्थयत् यत् ते जनहिताय विधायकानां सकारात्मकपरिणामानां सूचनां प्रसारयेयुः। तेन आशा प्रकटिता यत् विधानमण्डलानि 47-अधिक-200 यावत् विकसित भारतस्य स्वप्नं पूरयितुं कार्यं करिष्यन्ति। भारतीय ऋतुविज्ञान विभागेन श्वः पूर्वोत्तरराज्येषु बिहार, बंगाल, तेलंगाना, उत्तराखण्ड प्रभृतिषु च तीव्रात् अतितीव्रतर वृष्टेः अनुमानं संसूचितम्। ऋतुविभागेन हरियाणा, चण्डीगढ़, हिमाचल प्रदेश, आंध्र प्रदेश, छत्तीसगढ़, मध्यप्रदेश, तटीय कर्नाटक, कोंकण, गोवा, मध्य महाराष्ट्र, ओडिशा, विदर्भादिष्वपि अद्य अतिवृष्टेः भविष्यवाणी कृता। सात्विक साईराज रंकीरेड्डी चिराग शेट्टी युगलेन हांगकांग मुक्त बैडमिंटन प्रतिस्पर्धायाः निर्णायकद्वन्द्वे प्रविष्टः। भारतीय क्रीडकैः अद्य प्रातः प्रागुपान्त्यचक्रे चीनी ताइपे इत्यस्य चेन चेंग कुआनं लिन बिंग वेई च 21-17, 21-15 अंकैः पराभूतः। बॉक्सिंग इति मुष्टामुष्टि प्रतियोगितायां भारतीय जैस्मिन लैम्बोरिया नूपुर शिवराणं च ब्रिटेन देशे
विश्वप्रतिस्पर्धायां महिलावर्गस्य निर्णायकद्वन्द्वे प्रविष्टे इति वार्ताः।